ॐ श्रीगणेशाय नमः अतः माता अष्टोत्तरशत नामावली ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयाये नमः ॐ पद्माक्ष्रेय नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजाय नमः ॐ पुस्तकद्रते नमः ॐ ज्ञानमुद्राये नमः ॐ रमाये नमः ॐ पराय नमः ॐ कामरूपाय नमः ॐ महाविद्याये नमः ॐ महापातनासिन्ये नमः ॐ महाश्रयाये नमः ॐ मालिन्ये नमः ॐ महाभोगाये नमः ॐ महाभुजाय नमः ॐ महाभागाय नमः ॐ महोत्साहाय नमः ॐ दि्याङ्गाय नमः ॐ शूरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ सीताय नमः ॐ विमलाय नमः ॐ विश्वायै नमः ओं विद्युन्मालाय नमः ओं वैष्णव्ये नमः ओं चंद्रिकाये नमः ओं चंद्रवदनाये नमः ओं चंद्रलेखा नमः ओम ओं नमः ओम ओं नमः ओम देवये नमः ॐ दिव्य अलङ्कारभूषिताय नमः ॐ वाग्देव्ये नमः ॐ वसुधाये नमः ॐ तीव्राय नमः ॐ महाभद्राय नमः ॐ महाबलाये नमः ॐ महाभोगदाय नमः ॐ भारत्ये नमः ॐ भामाये नमः ॐ गोविन्दायै नमः ॐ गोमत्यै नमः ॐ शिवायै नमः ॐ जटिलाय नमः ॐ विन्ध्यवासाय नमः ॐ विन्ध्याचलविराजताय नमः ॐ चण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्मय नमः ॐ ब्रह्मज्ञानिकसाधनाय नमः ॐ सौधमिन्यै नमः ॐ सुधमूर्त्ये नमः ॐ सुभद्राय नमः ॐ शपूजिताय नमः ॐ सुवासिन्यै नमः ॐ शूनसाय नमः ॐ विनिद्राय नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूपाय नमः ॐ विशालाक्षे नमः ॐ ब्रह्मजायायै नमः ॐ महाफलायै नमः ॐ त्रैमूर्तये नमः ॐ त्रिकाग्नाय नमः ॐ त्रिगुणाये नमः ॐ शास्त्ररूपिण्ये नमः ॐ शुम्भासुरुप्रमथिन्यै नमः ॐ शुभदायै नमः ॐ स्वरात्मिकायै नमः ॐ रक्तबीजहिन्त्रये ॐ रक्तबीजनिहन्त्रये नमः ॐ चामुण्डाय नमः ॐ अम्बिकायै नमः ॐ मुण्डकायप्रहरणाय नमः ॐ धूम्रलोचनमर्दनाय नमः ॐ सर्वदेवस्तुताय नमः ॐ सौम्याय नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कालरात्रे नमः ॐ कलाधाराय नमः ॐ ॐसौभाग्यदायिन्य नमः ॐ वाग्देव्ये नमः ॐ वरारोहायै नमः ॐ वाराय नमः ॐ वारिजासनाये नमः ॐ चित्राम्बराय नमः ॐ चित्रगन्धाये नमः ॐ चित्रमालविभूषिताय नमः ॐ कान्ताये नमः ॐ कामप्रदाय नमः ॐ वन्ध्याय नमः ॐ विद्यादर्शपूजिताय नमः ॐ श्वेतासनाय नमः ॐ नीलभुजाय नमः ॐ चतुर्वर्गफलप्रदाय नमः ॐ चतुरानन्दसाम्राज्याय नमः ॐ रक्तमध्याय नमः ॐ निरञ्जनाये नमः ॐ हंसासनाय नमः ॐ नीलजङ्गाय नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः इति श्रीसरस्वतीमाता अष्टोत्तरशत् नामावली